ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ सोमः पुनानो अर्षति सहस्रधारो अत्यविः वायोरिन्द्रस्य निष्कृतं पवमानमवस्य वो विप्रमभिप्रगा आयता सुष्वाणं देववे एतये पवन्ते वाजसातये सोमा सहस्रपाजसः गृणाना देववे एतये उत नो वाजसातये पवस्व बृहतेरिषाः द्युमदिन्दो सुवीर्यं तेन सहस्रिणं रयिं पवन्तामा सुवीर्यं सुफाना देवास इन्दवः अत्या आहियानानहेतृभिरसृग्रं वाजसातये विवारमव्यमाशवाः वाश्रा अर्षन्तीन्दवोऽभिवत्सन्नदेनवाः दधन्विरे गभस्त्योः जुष्ट इन्द्रा आयमत्सरः पवमानकनिक्रदत विश्वा अपद्विषो ओजहि अपघ्नन्तो अराणः पवमानाः स्वर्दृशाः यो न आवृतस्य सीदत। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।